भविष्यपुराणम् उत्तरपर्व षण्णवतितमोऽध्यायः नक्तोपवासविधानवर्णनम्। श्रीकृष्ण उवाच अथ नक्तोपवासस्य विधानं शृणु पाण्डव। येन विज्ञातमात्रेण नरो मोक्षमवाप्नुयात्। येषु तेषु च मासेषु शुक्लपक्षे चतुर्दशीं ब्राह्मणं भोजयित्वा तु प्रारभेत् ततो व्रतम्। मासि मासि भवन्ति द्वावष्टम्यौ च चतुर्दशी शिवार्चनरतो भूत्वा शिवध्यानैकमानसः वसुधाभाजनं कृत्वा भुञ्जीयान्नक्तभोजनम्। उपवासात् परं भैक्ष्यं भैक्ष्यात् परमयाचितम् अयाचितात् परं नक्तं तस्मान्नक्तेन भोजयेत्। देवैश्च भुक्तं पूर्वाह्ने मध्याह्ने मुनिभिस्तथा अपराह्ने च पितृभिः सन्ध्यायां गुह्यकादिभिः। सर्वलोकान् अतिक्रम्य नक्तभोजी सदा भवेत्। हविष्ये भोजनं स्नानं सत्यमाहारलाघवम्। अग्निकार्यो ह्यदशय्यो नक्तभोजी सदा भवेत्। एवं संवत्सरस्यान्ते व्रतपूर्णस्य सर्पिषा पूर्णकुम्भोपरिस्थाप्य पूजयेच्च सुशोभने। कपिला पञ्चगव्येन स्थापयेन् मृण्मयं शिवं। फलं पुष्पं यवक्षीरं दधीदूर्वाङ्कुरांस्तदा। फलं पुष्पं यवक्षीरं दधीदूर्वाङ्कुरांस्तथा। तत्कुम्भानां जलोन्मिश्रम् अर्घ्यम् अष्टाङ्गमुच्यते। शिरसा धारयित्वा तु जानुकृत्वा मयीतले। महादेवाय दातव्यं गन्धपुष्पं यथाक्रमम्। भक्ष्योदेनैर्बलिं कृत्वा प्रणम्य परमेश्वरीं। धेनुं वा दक्षिणां दद्यात् वृषं वापि धुरन्धरम्। श्रोत्रियाय दरिद्राय कल्पव्रतविदाय च यो ददाति शिवे भक्त्या तस्य पुण्यफलं शृणु। विमानमर्कप्रतिमं हंसयुक्तम् अलङ्कृतम् आरूढोऽप्सरसां गीतैर्याति रुद्रालये सुखम्। स्थित्वा रुद्रस्य भवने वर्षकोटिशतत्रयम्। इह लोके नृपश्रेष्ठ ग्रामलक्षेश्वरो भवेत्। यश्चाष्टमीषु च शिवासु चतुर्दशीषु यश्चाष्टमीषु च शिवासु चतुर्दशीषु नक्तं समाचरति शास्त्रविधानदृष्टम्। स्वर्गाङ्गनाकलरवाकुलितं विमानम् आरुह्य याति स सुखेन सुरेशलोकम्। आरुह्य याति स सुखेन सुरेशलोकम्। इति श्रीभविष्ये महापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे षण्णवतितमोऽध्यायः।